ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ पञ्चमोऽध्यायः। श्रीशुक उवाच द्वारीदुन्यद्या ऋषभकुरूणां मैत्रेयमासीनम् अगाधबोधम् क्षक्तोपसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। विदुर उवाच सुखाय कर्माणि करोति लोको न तैः सुखं वान्यदुपारमं वां विन्देद भूयस्तद एव दुःखं यदत्र युक्तं भगवान् वदेनः। जनस्य कृष्णाद्विमुखस्य दैवात् अधर्मशीलस्य दुःखितस्य अनुग्रहायेक चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिशपद्मशंसः सम्राधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्द्रो भगवान् त्रैधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनः स्वेक इदं निवेश्य शेते गुहायां सनिवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विदत्ते द्विजगोऽसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्त्यतृप्तिशृण्वदाम्न सुशोकमौलेञ्जदिरात्मृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकानलोकान् सकलोकपालान् अच्छीक्लिप्त्यत्र हि सर्वसत्त्वात् अनिकाय भेदोऽधिकृतप्रतीतः येन प्रजानामुद आत्मकर्म रूपाभिधानां च भिदां विद्यदत्त नारायणो विश्वसृडात्मयोनि एतच्च नो वृणय वर्णय विप्रवर्य परावरेषां भगवान् व्रतानि श्रुतानि मे व्यासमुखादभीष्णम् अतृप्नुमक्षुल्लसुखावनाहानां तेषामृते कृष्णकथामृतौखात् कतृप्नुयातीर्थपदोभिधानात् सत्रेषु वत्सूरुभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यादो भवप्रदां गेहर्यतिं छिन्नत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मृनृणां ग्राम्य सुखानुवादैर्मदिर्गृहीता कुतु नु हरे कथायां सा श्रद्धानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखात्ययमाशु दत्ते तान् शोच्य शोच्यान विदोऽनुशोचे हरे कथाया विमुखानखेन क्षिणो निदेवो निमिषस्तु येषाम् आयुर्विर्धावाद गतिस्मृतीनां तदस्य कौशारवशर्म धातुर्हरे कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्थबन्धो शिवाय न कीर्तय तीर्थकीर्तेः स विश्वजन्मस्थिति संयमार्थे कृदावतार प्रगृहीत शक्तिः चकार कर्माण्यति पूरुषाणि यानीश्वर कीर्तयदानि मह्यम् श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्राशौचारविमुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन् मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वन्युग्रह्णता कीर्तिं विदन्वदालोके आत्मनो दोक्षजात्मनः नैतचित्रं त्वयि क्षत्तर्बादरायण वीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापात् भगवान् प्रजा संयमनो यमः भ्रातुक्षेत्रे भुजिष्यायां जातसत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अदते भगवल्लीला योगमायोपबृह्यिताः विश्वस्थित्युद्भवान्दार्था वर्णयाम्यनुपूर्वशः भगवानेक आसीदम् अग्र आत्मात्म विभुः आत्मे चानुगदावात्मा नानामत्युपलक्षणः स वा एष तदा द्रष्टा नापश्य दृश्यमेकराड्
मेने सन्दविमात्मानं सुप्तशक्तिरस्तु दृक् सा वा एतस्य संद्रष्टकु शक्तिसदः सदात्मिका माया नाम महाभाग विभुः कालवृत्त्या तु मायायां गुणमय्या मधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् तदो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मानदेहस्थं विश्वं व्यञ्जस्तमनमोनुदक सौम्यं च गुणाकालात्मा भवद्दृष्टिगोचरः आत्मानं व्यगरोदात्मा विश्वस्यास्य सृक्षया महत्तत्त्वाद्विकुर्वाणादहं तत्त्वं व्यजाजयत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधाम् अहं तत्त्वाद्विकुर्वाणां मनो वैकारिकादभूद् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यदखं लिङ्गमात्मनः कालमायांश योगेन भवद्वद्वीक्षितं नभः नभस्सोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे निलम् अनिलोऽपि विकुर्णवाणो नभस्सोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांशयोगतः ज्योतिषाम्भोऽनुसंसृष्टं विकुर्वद्ब्रह्म वीक्षितं महीं गन्धगुणामाधात् कालमायांशयोगतः भूतानां नभ आदीनां यद्यद्भव्यावरारवं तेषां परानुसंसर्गात् अधासंख्यं गुणान् विदुः एते देवा कला विष्णोः कालमायाशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुप्राञ्जलयो विभुम् देवा ऊचुः नामामदे देवपरादविन्दं प्रपन्नतापोपशमादपत्रं यन्मूलकेदायदयोञ्जसोरुं संसारदुःखं बहिरुत्क्षिपन्ति धातर्यदस्मिन् भव ईश जीवात् तावत्त्रयेणोपहता च न शर्मा आत्मन् लभन्ते भगवत्सवाघ्रि छायां सविद्यामद आश्रयेम मार्गन्धि यत्ते मुखपद्मनीडै छन्दः सुपर्णैर्ऋषयो विविक्ते यस्याखमर्षोदसरिद्वदायाः पदं पदं तीर्थपदप्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्ते सरोजपीठं विश्वस्य जन्मस्थिति संयमार्थे कृदावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सदि देहगेहे ममाहामित्युदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन् पदाब्जं तान् वै हृदस्त्यति विरक्षिभिर्ये पराहृदान्तर्मनसः परेश अधो न पश्यन्त्युरुयाय नूनं ये ते पदन्यास विलासलक्ष्म्याः पानेन ते देव कदा सुधायाः प्रवृद्ध भक्त्या विशदाशया दे वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्डिदिन्द्रियधिक्ष्ण्यं तदा परे चात्मसमाधियोग बलेन जित्वा प्रकृतिं बलिष्ठं त्वामेव धीरा पुरुषं विशन्ति तेषां श्रमस्या तु सेवया ते तत्ते वयं लोकसुसृक्षयाद्य त्वय्यानुसृष्टा स्त्रिभिरात्मभिः स्म सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेते यावद्बलिं तेजकरामकाले यथा वयं चान्दमदाम यत्र यथोपशेषां त इमे हि लोका बलिं हरन्दो न मदन्त्यनूकाः त्वं न सुराणामसि सान्वयानां कूढस्थ आद्यपुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेदस्त्वजायां कविमाददेजः
ततो वयं सत्प्रमुखाय धर्ते बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षु परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे पञ्चमोऽध्यायः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।